Chapter 9, Sloka 26. Patram pushpam phalantoyam. Patram pushpam phalantoyam. Patram pushpam phalantoyam. Yo me bhaktya prayachati. Yo me bhaktya prayachati. Yo me bhaktya prayachati. Patram pushpam phalantoyam. यो मे भक्त्या प्रयच्छति। पत्रं पुष्पं फलन्तोयं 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 यो मे भक्त्या प्रयच्छति। तदहं भक्त्युपहृतं। तदहं भक्त्युपहृतं। तदहं भक्त्युपहृतम्। अश्नामि प्रयतात्मनः। अश्नामि प्रयतात्मनः। अश्नामि प्रयतात्मनः। तदहं भक्त्युपहृतम्। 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 अश्नामि प्रयतात्मनः। पत्रं पुष्पं फलन्तोयं यो मे भक्त्या प्रयच्छति। तदहं भक्त्युपहृतम्। अश्नामि प्रयतात्मनः। Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.